अथ श्रीस्वयं व्यक्तगिरीशमङ्गलं कल्याणवेङ्कटेशो यो वक्षस्थश्रीधराधवः स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गलम् शकलः पतितो यत्र वेङ्कटशिखरालयात् स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गलं यत्प्रसादबलेनाभूत् सुशर्माचाप्तसन्ततिः स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गलं संसेवितश्च यो भक्त्या ठङ्कनार्यगृहोदितैः स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गळम् प्रार्थितो मुचुकुन्देन नित्यसान्निध्यभूतये स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गलम् अस्मत्कुलोदितैर्नित्यं सेवितं यत्पदाम्बुजं स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गलं कुलादिदैवतं स्वान्ते सदैवानुस्मराम्यहं स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गलम् ईप्सितं भक्तिभावत्वं यत्पादकमले मया स्वयं व्यक्तगिरीशाय वेङ्कटेशाय मङ्गलं यस्यामरावतीर वासिनः कृपया मया अनन्तेन कृतं भूयान् मङ्गलं मङ्गलः